ଆଜି ଆମର ଶନି ମେଳା ହେଉଛି, ଚାଲନ୍ତୁ ଦେଖିବା କେମିତି କ'ଣ ସବୁ ପୂଜା ହେଉଛି। सर्वेषां स्वस्तिर्भवतु, सर्वेषां पूर्णं भवतु, सर्वेषां मङ्गलं भवतु। ॐ श्री विधिमाचरेतं श्रीविष्णवे नमः। श्रीविष्णवे नमः। श्रीविष्णवे नमः। पापहं पापकर्म औतासिकसमस्यां कदम्बमालिं पृष्ठं ध्यायन्ति नास्ति दुर्गतिम्। अभिवृत्त्यार्थसिद्ध्यार्थं पूजितस्य श्रीरूपे সর্ববিঘ্ন বিনাশায়। এটা মুঠা করিয়া গণাধিপত নম। বিঘ্নমস্তু, অবিঘ্নমস্তু, অবিঘ্নমস্তু। গঙ্গে চ যমুনে চ গোদাবরী সরস্বতী নর্মদে সিন্ধু কাবেরী লক্ষ্মী সন্ধি হে বিষ্ণু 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 শুক্লাং বরং বিষ্ণু শুক্লাং বিকট বিঘ্ননাশ বিনায়কদন্তায় নমঃ। तस्मै गणाधिपतयेभ्यं नमः। आनन्दद्वारसदृष्टाकरे सुनिश्चित सर्वदानन्दं प्रकृते सन्दर्भव्रतं सुवर्णार्थवातभूमिय प्रतयते वायुकृतस्यो धारा प्रकाश महादेव सर्वत्र चन्द्र। सर्वदा इन्द्राद्या दशदिगपाल चरणारविन्दे दुर्भावद्रकाख्यं पुष्पाणुसेन्द्रशिवानं ग्रामदेवते चरणारविन्दे दुर्भावद्रकाख्य ग्रामदेवते गणपति पञ्चदेवता व्यामठमस्तामस्ति स्थिररभव गणपतये नमः। एषोऽहं स्थापयामि केतवे तदातु देवाय इष्टार्थे विनियोगस्ते ब्राह्मण नक्षत्रारोहण। କେତେ ଜୋରେ ବାଜୁଛି, ମୁଁ ଫୁଙ୍କି ପାରୁନି। ସବୁ ସବୁ ବାଜିବ, ବାଜିବା ଠିକ। ଏତତ ସଂରାହ କେତବେ ହୃଦୟବାୟୁଭ୍ୟଂ ନମో ନମଃ। ହୃଦୟବାୟୁଭ୍ୟଂ ନମଃ। ନବଗ୍ରହାୟ ସୈତନକସ୍ୟ ଏಂ ଛାୟାଗର୍ଭସମଭବୋ ରବିସୁତः ପୁରୋବେଶୁ ବିରୁদ্ধं ପ୍ରିୟः କେତୁଦେବତା କେତୁପୂଜା କର୍ମणि ବିନିଯୋଗः। ॐ कां केतवे नमः। ॐ केतुः गुणवनमुष्टाभ्यां नमः। केतवे तद्निव्यास्व। ॐ शुक्रमहाग्राय स्वायं शुक्रमहाग्राय। ॐ शं शनीश्वराय स्वायं शनीश्वराय। ॐ केतुमहाग्राय स्वायं केतुमहाग्राय। आदित्य नवग्रहाय स्वा नवग्रह देवताय स्वा नवग्रह प्रत्येक मालिकेश्वर नमः। ପୂଜା ସରିବା ପରେ ଟିକେ ଭୋକ ଲାଗିଲା, କ୍ଷୀରି ଟିକେ ଖାଇଦେଉଛି। ସାରିଲା ପରେ ଭୋଗ ବଣ୍ଟା ଯିବ।